గుడ్ మార్నింగ్ అందరూ ఎలా ఉన్నారు నేనైతే చాలా చాలా బాగున్నాను ఫ్రెండ్స్ మీరందరూ కూడా బాగుండాలి అందులో నేను ఉండాలి అనుకుంటాను ఆ శివయ్య ఆశీస్సులు మనందరి మీద ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను ఈ వీడియో కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్ కమెంట్ చేయండి ఫ్రెండ్స్ మీ కమెంట్ చూస్తే నాకు ఇంకా ఎంతో ఉత్సాహం కలుగుతుంది ఫ్రెండ్స్ ఇక పూజలోకి వెళ్తామా ఫ్రెండ్స్ రండి नमस्सिवाय बिल्वास्टकम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं चत्रियाइदं त्रिजन्म पापसंहारं एक बिल्वं सिवार्पणं त्रिसाकैः बिल्वपत्रैश्चाच्चिद्रैः कोमलैः तव पूजां करिष्यामि एक बिल्वं കോട്ട കനാമഹം തിലപര്തോടയ കം ശിർപ്പം കാശീക്ഷേത്രനിവാസഭൈരവദർശനം പ്രയാഗേ മാധവം ദൃഷ്വാം ശിവാർപ്പം स्थित्वा निराहारो महेश्वरः नक्तं हौष्यामि देवे सा एकबिल्वं शिवार्पणम् रामलिङ्गप्रतिष्ठा च वैवाहिक कृतं तधा तटाकानि च सन्धानम् एकबिल्वं शिवार्पणम् अखण्डबिल्बपत्रञ्च आयितं शिवपूजनम् कृतं नाम सहस्रेण एकबिल्वं शिवार्पणम् उमया सह देवे स नन्दिवाहनमेव च भस्मलेपनसर्वाङ्गम् एकबिल्वं शिवार्पणम् शालग्रामेषु विप्राणां तटाकं दशकूपयः यज्ञकोटिसहस्रश्च एकबिल्वं शिवार्पणम् दन्तिकोटिसहस्रेषु अश्वमेतशतक्रतौ महादानम् एकबिल्वं शिवार्पणम् बिल्वानां दर्शनं पुण्यं स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् सहस्रवेदपाठेषु ब्रह्मस्थापनमुच्यते अनेकव्रतकोटीनाम् एकबिल्वं शिवार्पणम् अन्नदानसहस्रेषु सहस्रोपनयनं तदा अनेकजन्मपानि एकबिल्वं शिवार्पणम् बिल्वस्तोत्रमिदः पुण्यं यः ಶಲೋಕ ಅಪ್ನೋತಿ ಎಕಬಿಲ್ವಂ ಶಿವಾಂ ನಮ ಶಿವಾಯಾಯ ಓಂ ನಮ ಶಿವಾಂ ನಮ ಶಿವಾಯ ಓಂ ಹರ ಹರ ಮಹಾದೇವ ಶಂಭೋ ಶಂಕರ ಶಂಭೋ ಶಂಕರ